मातृश्री अनुवर्तयन्तु। श्रूयते वा सर्वेभ्यः? आम् श्रूयते। अस्तु अस्तु। श्री गुरुभ्यो नमः। सर्वेभ्यः अद्यतन कक्ष्यां प्रति स्वागतं, नमस्काराश्च। प्रश्नाः सन्ति वा पूर्वत्र कक्ष्यायां? नास्ति महोदय। अस्तु, ह्यः किं प्रवृत्तम् इति किञ्चित् पश्यामः। तत्र किं जातं पूर्वम् इति चेत् तत्र व्याकरणशब्देन किमुच्यते इति विचारः आरब्धः। व्याकरणशब्देन सूत्रमुच्यते वा अथवा शब्दः उच्यते वा इति विचारे क्रियमाणे यदि सूत्रमुक्तं सूत्रं न व्याकरणम् इति निर्णीतम्, एवं शब्दोऽपि न व्याकरणं, शब्दः व्याकरणशब्देन नोच्यते, व्याकरणशब्दस्य अर्थः शब्दः अपि न इति निर्णीतं ह्यः कक्ष्यायां। तर्हि व्याकरणशब्देन किम् उच्यते इति चेत् लक्ष्यलक्षणसमुदितं व्याकरणं भवति। व्याकरणशब्देन सूत्रं सूत्रशब्दसमुदायः यः वर्तते सः व्याकरणशब्देन उच्यते। तत्पक्षे यः दोषः प्रदर्शितः सः अपि वारितः। यदि सूत्रसमुदायः व्याकरणशब्देन उक्तः स्यात् तर्हि यः केवलं सूत्राणां पारायणं करोति सः वैयाकरणः कथं भवति इति आक्षेपः कृतः। तत्प्रति उत्तरं च दत्तं। तदुत्तरं सूत्रमपि व्याकरणं भवितुम् अर्हति इति पक्षः आरब्धः आसीत्। यदि सूत्रं व्याकरणं भवितुम् अर्हति तर्हि पूर्वं ये दोषाः प्रदर्शिताः आसन् तेषां दोषाणां वारणं कथम् इति विचारः आरब्धः। तत्र षष्ठ्यर्थः अनुपपन्नः स्यात्। तत्र षष्ठ्यर्थः इत्युक्तौ पूर्वं यदि सूत्रं व्याकरणशब्देन उक्तः स्यात् तर्हि व्याकरणस्य सूत्रम् इति या व्युत्पत्तिः अस्माभिः उच्यते सूत्रस्य सूत्रमिति इति स्यात्। व्याकरणस्य सूत्रम् इति षष्ठ्यर्थः अनुपपन्नः इति आक्षेपः कृतः। तत्प्रति किं समाधानं दत्तम् इत्युक्तौ अवयवावयवीभावसम्बन्धे षष्ठी अत्र उपपद्यते, यथा राहोः शिरः इत्यत्र अवयवावयवीभावसम्बन्धे षष्ठी उपपद्यते। तद्वदत्रापि व्याकरणम् इत्यस्य अर्थः सूत्रमिति यदि स्वीक्रियते तर्हि सूत्रस्य सूत्रम् इति षष्ठ्यर्थः उपपद्यते इति साधितमासीत्। अपि च मया किञ्चित् दृष्ट्वा आगच्छन्तु पूर्वतरम् इति उक्तमासीत्, स्मरन्ति वा? आं महोदय। दृष्टं वा? आम्, श्रुत्वा पठित्वा आगतवती। सः प्रश्नः पृच्छति चेत् अहम् उत्तरं दातुं शक्नोमि। प्रश्नः कः इत्युक्तौ तत्र यदि व्याकरणशब्दस्य सूत्रमित्यर्थः स्वीक्रियते तर्हि शब्दाप्रतिपत्तिः इति दोषः प्रदर्शितः पूर्वं। तस्य दोषस्य विवरणं करोति वा? आम्, शब्दप्रतिपत्तिः इत्युक्ते तत्र प्रतिपत्तिः इत्युक्ते ज्ञानं न, तर्हि शब्दानां ज्ञानं न भवति। तस्य विषये तत् दत्तमासीत्। तर्हि तदा कथं तर्हि शब्दानां ज्ञानं न भवति चेत् तत्र पुनः एकम् आसीत् यत् किं षष्ठीविभक्तेः विषये पुनः भवती पृष्टवती। तर्हि यथा अवयवी भावविषये आसीत् तथा यथा उत्तरपाञ्चालः एवं वयं वदामः चेत् तद् प्रदेशे केवलम् उत्तरपाञ्चालस्य विषये नास्ति, तर्हि तत् समुदाय एव इत्युक्ते तत्
निर्देशनार्थम् अस्ति। सम्यक्, भवत्या उच्यमानं सम्यक्। सः विचारः कुत्र इत्युक्तौ शब्दशब्दः व्याकरणशब्देन नोच्यते इत्यत्र सः विचारः उक्तः आसीत्। उत्तरे पाञ्चालाः पूर्वे पाञ्चालाः इति। मम प्रश्नः कः इत्युक्तौ इदानीं व्याकरणशब्दस्य सूत्रम् इत्यर्थः स्वीक्रियते चेत् दोषाः प्रदर्शिताः आसन् खलु। पूर्वं दोषद्वयं प्रदर्शितम् आसीत्। एकं षष्ठ्यर्थः नोपपद्यते इति, तस्य समाधानं दत्तं। तत्र अवयवीभावसम्बन्धे षष्ठी भवितुम् अर्हति इति दत्तम्। इदानीं द्वितीयः दोषः उक्तः आसीत् खलु। यदि शब्दशब्देन सूत्रम् उक्तं स्यात् तर्हि शब्दाप्रतिपत्तिः इति एकं वार्तिकं पठितम् आसीत् पूर्वं भाष्यकारैः। तस्य कः अर्थः इति मम प्रश्नः। आमाम्, हरि ओं, श्रूयते वा? हरि ओं महोदय, श्रूयते? अस्तु। यदि न ज्ञातम् अहं वदामि पुनः, न ज्ञातं चेत् न ज्ञातमिति, नावगतमिति वदन्तु। पुनरेकवारं वदन्तु महोदय। अस्तु, वदामि। किं वक्तव्यं? महोदय, ल्युडन्तविषये तु सूत्राणां विषये एव आसीत् न वा? तर्हि अत्र शब्दे ल्युडर्थः इति तावत् कस्मिन् पक्षे वदन्तु? शब्दाप्रतिपत्तिः इति विषये नास्ति। व्याकरणशब्देन शब्दः न उच्यमानः इति विषये ल्युडर्थः आसीत्। ततः पूर्वमेकं वार्तिकमस्ति, पश्यतु भगिनि, शब्दाप्रतिपत्तिः इति पूर्वम् अस्माभिः पठितमासीत्। तस्य कः अर्थः इति प्रश्नः। अन्येपि प्रयत्नं कर्तुं शक्नुवन्ति। वदन्ति अहम् उत अहं वदामि वा? वदन्तु महोदय। आमां, भवती एव वदतु। परन्तु तद् समुदायस्य विषये आसीत् किं? शब्दप्रतिपत्तिः न, शब्दाप्रतिपत्तिः इति यदि व्याकरणशब्देन सूत्रम् इत्यर्थः स्वीकृतः स्यात् तर्हि शब्दाप्रतिपत्तिः इति दोषः। कः अर्थः तस्य इति चेत् शब्दानां व्युत्पत्तिः न। इदानीं शब्दाप्रतिपत्तिः इत्युक्तौ व्याकरणात् शब्दाः उत्पद्यन्ते इत्यर्थः खलु। इदानीं व्याकरणात् शब्दाः उत्पद्यन्ते इत्युक्तौ व्याकरणशब्दस्य कः अर्थः स्वीकृतः अस्माभिः? सूत्रम् इत्यर्थः स्वीकृतः खलु। सूत्रम् इत्यर्थः स्वीकृतः इति कृत्वा सूत्रेण शब्दाः उत्पद्यन्ते इत्यर्थः प्राप्यते। यदि व्याकरणशब्दस्य सूत्रम् इत्यर्थः स्वीक्रियते तर्हि सूत्रेण शब्दाः उत्पद्यन्ते इत्यर्थः प्राप्यते। इदानीं केवलं सूत्रेण शब्दाः न उत्पद्यन्ते खलु, व्याख्यानतः अपि किं शब्दाः उत्पद्यन्ते, व्याख्यानतः अपि शब्दाः उत्पद्यन्ते इत्यस्मात् यदि व्याकरणशब्दस्य सूत्रमित्यर्थः स्वीकृतः स्यात् तर्हि केवलं सूत्रेण शब्दानां प्रतिपत्तिः, व्याख्यानादिना शब्दानाम् अप्रतिपत्तिः इति स्यात्। सः दोषः
यतः व्याख्यानादिभिरपि शब्दानां प्रतिपत्तिः भवति इति कृत्वा दोषः स्यात्। अतः व्याकरणशब्दस्य सूत्रम् इत्यर्थः न स्वीकर्तव्यः इति पूर्वम् उक्तमासीत्। स्मृतं वा? आम् आम् आम्। तदेव पूर्वत्र पठामि अहं। शब्दानां च अप्रतिपत्तिः प्राप्नोति, व्याकरणात् शब्दान् प्रतिपद्यामहे इति। न हि सूत्रतः एव शब्दान् प्रतिपद्यन्ते, किं तर्हि व्याख्यानतश्च इति पूर्वं पठितमासीत् अस्माभिः। आम् खलु? सः दोषः। अतः तस्य दोषस्य इदानीं परिहारः वक्तव्यः सूत्रपक्षे। अस्तु। इदानीं स्मृतं खलु? आम् आम्। स्पष्टं तर्हि? आम् आम्। तर्हि इदानीं व्याख्यानतः इत्युक्ते समुदितम् अस्ति तस्य विषयेण इदानीं वक्तव्यम्। न भगिनि, व्याख्यानं नाम इदानीं पश्यतु, व्याकरणशब्दस्य सूत्रम् इत्यर्थः स्वीक्रियते चेत् सूत्रात् शब्दान् वयं जानीमः इत्यर्थः प्राप्यते खलु? आम्। इदानीं व्याख्यानं नाम सूत्रभिन्नं विवरणम्। व्याख्यानम् इत्युक्तौ इदानीं व्याकरणशब्दस्य सूत्रम् इत्यर्थः स्वीक्रियते चेत् केवलात् सूत्रात् शब्दस्य ज्ञानं भवति इत्यर्थः प्राप्यते खलु? केवलात् शब्दात् सूत्रस्य शब्दानां ज्ञानं न भवति अस्माकम्। अपि च विवरणं क्रियते खलु आचार्यैः, तादृशविवरणादपि शब्दानां ज्ञानं भवति। अतः व्याकरणशब्दस्य सूत्रमित्यर्थः स्वीक्रियते चेत् व्याख्यानादिभिः शब्दानां ज्ञानं भवति खलु, तस्य सङ्ग्रहः न भवति इति दोषः। अस्तु। अतः व्याकरणशब्दस्य सूत्रम् इत्यर्थः स्वीकर्तुं न शक्यते इति पूर्वम् उक्तमासीत् खलु? इदानीम् आचार्याः किं वदन्तः सन्ति इत्युक्तौ, व्याकरणशब्दस्य सूत्रमित्यर्थम् अपि वयं साधयामः, सः पक्षः अपि समीचीनः खलु? यदि सः पक्षः समीचीनः तर्हि पूर्वं दोषः उक्तः आसीत् खलु, व्याकरणशब्दस्य सूत्रमित्यर्थः स्वीक्रियते चेत् व्याख्यानात् यः शब्दस्य प्रतिपत्तिः भवति तस्य सङ्ग्रहः कथम् इति प्रश्नः पृष्टः आसीत् खलु? तस्य इदानीम् उत्तरं वक्तव्यम्। अवगम्यमानं वा? आमां। तदिदानीम् उच्यते, सम्यक् भोः, व्याकरणशब्देन यदि सूत्रमित्यर्थः स्वीक्रियते तर्हि व्याख्यानादिभिः येषां शब्दानां ज्ञानं प्रतिपत्तिः भवति तस्यापि सङ्ग्रहः भवति इति। कथमिति चेत् व्याख्यानं कस्य क्रियते? सूत्रस्य खलु व्याख्यानं क्रियते। सूत्रस्यैव व्याख्यानम् अस्माभिः क्रियते इति कृत्वा सूत्रे एव शब्दाः ये वर्तमानाः तेषामेव व्याख्यानं क्रियमाणमिति कृत्वा यदि व्याकरणशब्दस्य सूत्रमित्यर्थः स्वीक्रियते तर्हि शब्दाप्रतिपत्तिः इति यः दोषः उक्तः आसीत् सः न सम्भवति, यतः व्याख्यानं सूत्रस्यैव क्रियते इति कृत्वा न दोषः इति। स्पष्टं वा? अन्येभ्यः? महोदय। अस्तु, इदानीं सः दोषः वारितः, तदेव उक्तम् अत्र भाष्यकारैः। पश्यन्तु, यद्यप्युच्यते शब्दाप्रतिपत्तिः इति, न हि सूत्रतः एव शब्दान् प्रतिपद्यन्ते, सूत्रतः एव शब्दानां प्रतिपत्तिः न, किं तर्हि व्याख्यानतश्च इति पूर्वम् उक्तमासीत्। परिहृतमेतत्, तदेव सूत्रं विगृहीतं व्याख्यानं भवति इति। सूत्रं यत् अस्माभिः पठितं वर्तते तस्यैव सूत्रस्य व्याख्यानं क्रियते इति कृत्वा व्याख्यानतः यत् येषां शब्दानां ज्ञानं भवति तज्ज्ञानं सूत्रस्यैव इति कृत्वा व्याकरणशब्दस्य सूत्रमित्यर्थः स्वीक्रियते चेत्
न दोषः इति। अग्रे पुनः प्रश्नः, ननु च उक्तं केवलादीनि चर्चादीनि व्याख्यानं वृद्धिः आत् ऐच् इति। किं तर्हि उदाहरणं प्रत्युदाहरणं वाक्याध्याहारः एतत् समुदितं व्याख्यानं भवति इति कृत्वा इदं सूत्रस्य व्याख्यानम् इत्युक्तौ किम्? उदाहरणं प्रत्युदाहरणं वाक्यानाम् अध्याहारः इत्येतत् समुदितं यद्भवति तदेव व्याख्यानमिति कृत्वा तादृशस्य सूत्रस्यैव व्याख्यानं क्रियते इति कृत्वा व्याकरणशब्दस्य सूत्रमित्यर्थः स्वीक्रियते चेत् सूत्रेणैव शब्दानां ज्ञानं जायमानमिति कृत्वा सूत्रस्यैव व्याख्यानं क्रियमाणमिति कृत्वा व्याख्यानतः शब्दानां ज्ञानं यज्जायमानं तदपि संगृहीतं भवति इति कृत्वा न अत्र दोषः इति। अवगतं वा? आम्। अविजानतः इति तत्र कदाचित् सूत्रात् समीचीनं ज्ञानं न भवति। कदा इत्युक्तौ यदा दुष्टं सूत्रं वयं पठामः तदैव तादृशात् सूत्रात् यस्य शब्दस्य ज्ञानम् अपेक्षितं तस्य शब्दस्य ज्ञानं न भवति इति अग्रे उच्यते। इत्युक्तौ सूत्रं यदि समीचीनं भवति, समीचीनं सूत्रं यद्यस्माभिः पठ्यते तादृशात् सूत्रादेव समीचीनं ज्ञानम् उत्पद्यते। यदि सूत्रं दुष्टं पठ्यते तादृशात् सूत्रात् शब्दस्य प्रतिपत्तिः न भवति इति कृत्वा दुष्टसूत्रपठनादेव इत्युक्तौ यत् असूत्रम् इत्युक्तौ दोषयुक्तं सूत्रं यदि वयं पठामः तर्हि तादृशात् सूत्रात् किं न भवति? शब्दानां प्रतिपत्तिः न भवति। सूत्रं यदि समीचीनं पठामः तर्हि तावत् शब्दानां प्रतिपत्तिरवश्यं भवति इति। यथा तत्र इको यणचि इति सूत्रं वर्तते। इको यणचि इत्यत्र इको अदचि इति किञ्चित् समीचीनं सूत्रं यदि न पठामः तर्हि इको यणचि इति सूत्रात् शुद्ध्युपास्यः इति सूत्रं शुद्ध्युपास्यः इति शब्दः प्रतिपद्यते। इत्युक्तौ शब्दस्य ज्ञानं भवति। तादृशस्य शब्दस्य ज्ञानम् असमीचीनं सूत्रं यदि पठामः तर्हि तावदेव न भवति। समीचीनं सूत्रं यदि पठामः तर्हि अवश्यं शब्दानां प्रतिपत्तिर्भवति इति कृत्वा व्याकरणशब्दस्य सूत्रम् इत्यर्थः अपि स्वीकर्तुं शक्यते इति साधयति भाष्यकारः। तदेव उक्तम्। अविजानतः एतदेवं भवति, सूत्रतः एव हि शब्दान् प्रतिपद्यन्ते, अतः च सूत्रतः एव, तस्मात् सूत्रतः एव शब्दान् प्रतिपद्यामहे। इत्युक्तौ व्याख्यानतश्चापि शब्दान् प्रतिपद्यामहे। तच्च व्याख्यानं कस्य इत्युक्तौ सूत्रस्यैव इति कृत्वा सूत्रतः एव किं शब्दान् प्रतिपद्यामहे। यः हि असूत्रं कथयेत् नादः गृह्येत। इत्युक्तौ यः असूत्रं समीचीनं सूत्रं कथयति सः समीचीनं शब्दं न प्रतिपद्यते इत्यर्थः। स्पष्टं वा? पङ्क्त्यर्थः अवगतो वा? आम्। प्रदीपः तत्र सूत्रतः एव इति पदच्छेदादिभिः सूत्रार्थस्यैव अभिव्यञ्जनात्। पदच्छेदादिभिः सूत्रार्थः एव उच्यते इति कृत्वा किं भवति? यदि समीचीनं सूत्रं न पठामः तर्हि शब्दानां ज्ञानं, समीचीनशब्दानां ज्ञानं न भविष्यति इत्यर्थः। आतः इति निपातः अतश्च हेतोः इत्यर्थः। आतः इत्ययं निपातः, तस्य अर्थः कः इत्युक्तौ अतः हेतोः, तस्मात् हेतोः सूत्रतः एव शब्दान् प्रतिपद्यामहे इत्यर्थः। नादः इति, नादः इत्यस्य कः अर्थः इत्युक्तौ न एतत् इत्यर्थः। अथवा नादः अर्थरहितत्वात्
घोषमात्रमेव गृह्यते इत्यर्थः। तत्र यदि असूत्रं समीचीनं सूत्रं न पठामः तत्र समीचीनः अर्थः अपि तेन सूत्रेण न प्रतिपद्यते इति कृत्वा यः अर्थः अभीप्सितः तादृशमर्थं न गृह्णीमः, सः अर्थः न गृह्यते चेत् शब्दानां प्रतिपत्तिः तेन न भवति इत्यर्थः। अवगतम्? आम् स्पष्टं खलु? आम् अस्तु, इदानीम् अग्रे अत्र तर्हि अन्ततो गत्वा सिद्धान्तः कः इत्युक्तौ व्याकरणशब्देन किम् उच्यमानं? शब्दो वा व्याकरणशब्दस्य अर्थः कः? शब्दः वा सूत्रं वा इति चेत् शब्दः व्याकरणशब्दस्य अर्थः न, सूत्रं व्याकरणशब्दस्य अर्थः न। तर्हि एतत् समुदितं शब्दसूत्रसमुदितं यद्वर्तते समुदायः सः व्याकरणशब्देन वक्तुं शक्यते, अथवा केवलं सूत्रमपि व्याकरणशब्देन वक्तुं शक्यते इति सिद्धान्तितम्। अवगतम्? अवगतं वा? आम् महोदय। तर्हि इदानीं व्याकरणशब्दस्य कः अर्थः? इत्युक्ते व्याक्रियन्ते अनेन। शब्दे व्याकरणम् इति पक्षे। न, इदानीं शब्दः व्याकरणम् इति पक्षः समीचीनो वा, सूत्रं व्याकरणम् इति पक्षः समीचीनो वा, अथवा शब्दसूत्रसमुदायः व्याकरणम् इति त्रिषु पक्षेषु कः पक्षः समीचीनः? समुदाय अपि समीचीनः। सम्यक्। समुदायमेव सम्यक्। समुदायः केवलं व्याकरणशब्देन उच्यते वा? शब्दान् केवलं समूह न। केवलः समुदायः न, अपि च इतोपि एकः पक्षः कः समीचीनः? सूत्रं। सम्यक्। तर्हि सर्वाभिरपि गृहीतमिति मन्ये। सूत्रं व्याकरणशब्देन उच्यते, अपि च सूत्रशब्दसमुदायः अपि व्याकरणशब्देन उच्यते इति समीचीनं। स्पष्टं खलु? अत्र अयं विचारः अत्र समाप्तः। अग्रे इदानीं व्याकरणे आदौ किम् अस्माभिः कृतम् इत्युक्तौ व्याकरणं नाम आदौ केषाम् उपदेशः कृतः? कस्य उपदेशः कृतः? सूत्राणां पूर्वं किं तत्र उपदिष्टम्? स्मरन्ति वा? किं तत्र उपदिष्टम्? इदानीं प्रत्याहारादिकं कैः क्रियते? अच् इति प्रत्याहारः क्रियते खलु अस्माभिः? आम्। सः प्रत्याहारः कैः क्रियते? कैः इत्युक्ते सम्यक् भगिनि, वर्णैः खलु क्रियते प्रत्याहारः? आम्। तर्हि वर्णानाम् उपदेशः पूर्वं कृतः खलु? आदौ पाणिनिना किं कृतम् इत्युक्तौ वर्णानाम् उपदेशः कृतः। माहेश्वरादागता माहेश्वरसूत्राणि पठितानि, तत्र माहेश्वरसूत्रेषु वर्णानाम् उपदेशः कृतः, एवं खलु? आम्। सः वर्णानाम् उपदेशः कुतः कृतः इति इदानीं भाष्यकाराणाम् आक्षेपः। अस्तु वा? वर्णानाम् उपदेशः कृतः खलु? सः वर्णानाम् उपदेशः कुतः कृतः इति प्रश्नः। यतः वर्णैः ये वर्णाः उपदिष्टाः तैः वर्णैः शब्दानां प्रतिपत्तिः भवति वा? गौः इति शब्दः यदि उपदिष्टः स्यात् तर्हि गौः इति शब्दस्य ज्ञानं भवति खलु? आम्। इदानीम् अ, इ, उ, ऋ, ल इति एवं वर्णम् उपदेशः क्रियते चेत् शब्दानां ज्ञानं भवति वा? न भवति खलु? न भवति। तर्हि वर्णानाम् उपदेशे कृते शब्दानां ज्ञानं न भवति इत्यस्मात् किमर्थं वर्णानाम् उपदेशः कृतः इति इदानीं भाष्यकाराणाम् आक्षेपः। अस्तु वा? अस्तु। सः एव आक्षेपः। पश्यन्तु, अथ
किमर्थ वर्णानाम् उपदेशः इति। न हि प्रदीपकाराः तस्य भाष्यकारस्य प्रश्नं सम्यक् प्रतिपादयन्ति। न हि वर्णोपदेशेन कस्यचित् साधुशब्दानाम् अनुशासनमिति भावः। कस्यचित् साधुशब्दस्य अनुशासनं वर्णेन न भवति इति कृत्वा कुतः वर्णानाम् उपदेशं करोति आचार्यः इति प्रश्नं करोति भाष्यकारः। अतः तदुपरि किं समाधानं, तस्य किं समाधानम् इत्युक्तौ वृत्तिसमवायार्थः उपदेशः, वर्णानाम् उपदेशः वृत्तिसमवायार्थः कृतः इति। स्पष्टं वा? सामान्यतः अहमेकं प्रश्नं पृच्छामि। इदानीं वर्णानाम् उपदेशस्य व्याकरणे किं प्रयोजनं दृश्यते? भवद्भिः किं दृष्टम्? प्रतिपादयन्ति वा किञ्चित्? वर्णानां किम्? एवं वर्णानाम् उपदेशात् किं प्राप्तम् अस्माभिः? वर्णेभ्यः एव प्रत्याहारः भवति न, वर्णैः प्रत्याहारः भवति। प्रत्याहारस्य प्रयोगं सूत्रेषु दृश्यते। समीचीनं भगिनि, समीचीनम् उत्तरम्। एतदेव उत्तरं तत्र वृत्तिसमवायार्थः उपदेशः इति यद्वार्तिकम् आरब्धं तत्र एतदेव एतस्यैव समाधानस्य विवरणं करोति भाष्यकारः। अस्तु, एकं प्रत्याहारसाधनार्थं वर्णानाम् उपदेशः इति एकम् उत्तरं समीचीनम्। अपरं किमपि उत्तरं प्रयच्छन्ति वा? इयं भगिनी काचित् वक्तुम् उद्युक्ता आसीत् तदा। भवतीनां नाम यदि जायिन् भवन्ति खलु, तत्र भवतीनां नाम यदि नाम्नः उल्लेखं कुर्वन्ति तर्हि मया प्रश्नाः प्रष्टुं शक्यन्ते भवतीनां सकाशात्। अतः अत्र किमपि ईमेल् ID अस्ति भगिनी, भवत्याः नाम किमिति मया न ज्ञायते। भवत्या किमपि वक्तुम् उद्युक्तं? महालक्ष्मी। महालक्ष्मी भगिनी वदतु। अहं यामिनी। अस्तु। I did not attend the previous 2-3 classes, so I am trying to listen and understand. From class, probably I will answer your questions, Bhagini. Shamyatam. It's okay, Bhagini. You can. Did you understand the question, Bhagini? No? Yes, sort of. I understood till the previous statement where you said, but now when you said about Varnanam, that part, now what you asked, I did not understand. It's an easy question, Bhagini. It's not about Mahabhashyam. It's an easy question about common Vyakarana. I'll explain. Why should we, the भाष्यकाराः किमर्थं वर्णानाम् उपदेशं कृतवन्तः इति सामान्यः प्रश्नः। एकम् उत्तरं सरस्वती भगिन्या दत्तम्। अच् इति प्रत्याहारसाधनार्थं वर्णानाम् उपदेशः कृतः इति एकम् उत्तरं तया दत्तम्। देयर इज एनी अदर आंसर्स यू कैन टेल, यू कैन एक्सप्लेन। महालक्ष्मी भगिनी किमपि? अहं प्रयत्नं करोमि। प्रत्यय भवति खलु अच्। सम्यक्। प्रत्याहारार्थं वर्णानाम् उपदेशं कृतं। सम्यक् सम्यक्, समीचीनम् उत्तरम्। इतोपि एकम् उत्तरं, प्रसिद्धम् उत्तरं किम् इत्युक्तौ लाघवार्थं व्याकरणं किमर्थं प्रवृत्तं? लघु च। सम्यक्, लघुभूतं सूत्रम् इत्युक्तौ लघुना उपायेन अस्माभिः पूर्वं दृष्टमासीत्। किमर्थं व्याकरणं प्रवृत्तम् इत्युक्तौ रक्ष ऊह आगम लघ्वसन्देहाः प्रयोजनानि इति पठितमासीत्, स्मरन्ति वा? व्याकरणस्य परमं प्रयोजनं किम् इत्युक्तौ रक्षोहागम लघ्वसन्देहाः प्रयोजनम् इति पठितमासीत्, स्मरन्ति वा? तत्र लघु, सम्यक्, तदेव। तत्र लघ्वर्थम् अध्येयं व्याकरणम् इति अस्माभिः पठितमासीत् खलु? लघुना, सम्यक्,
लघुसूत्रं भवेत् इति खलु उक्तं। लघुसूत्रं कथं साधयितुं शक्नुमः वयम्? एवं यदि वर्णानाम् उपदेशः क्रियते तर्हि खलु लघुभूतं सूत्रं कर्तुं शक्नुमः वयम्। यदि प्रत्याहारः आ, तत्र सूक्ष्म वदतु। सम्यक् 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 कर्तुं सम्यक् शक्यते, अतः हा, प्रत्याहारः उपयुज्यते। एवं स्थूलरूपेण विवरणं करोति। अच् सत्यं। इति सत्यं सत्यं। भवतीभिः यदुच्यमानं तदेव अग्रे भाष्ये उक्तं वर्तते, समवायार्थः उपदेशः इति इत्यत्र। यतः लघ्वर्थम् इत्युक्तौ प्रत्याहारार्थं, प्रत्याहाराः यदि क्रियन्ते तर्हि किं भवति तेन इत्युक्तौ लघुभूतेन सूत्रेण महदर्थं ज्ञापयितुं शक्यते। अतः एव वर्णानाम् उपदेशः कृतः इति भाष्यकाराः वदन्ति। अत्र पङ्क्तिसमन्वयं श्वः पश्यामः। अवगतं वा एतावत्? आं महोदय। अस्तु, तर्हि अत्र समापयामः। अस्तु, धन्यवादः महोदय। इतः परं यदा वयम् अग्रे अग्रे गच्छामः, प्रथममाह्निकम् अपि च प्रथममाह्निकं क्रान्त्वा यदि द्वितीयमाह्निकम् एवं प्रविशामः, तदा पूर्वत्र यदस्माभिः पठितं तदवश्यम् अपेक्षितं भवति। पूर्वत्र ये विचाराः उक्ताः तान् स्मृत्वैव अस्माभिः अग्रे गन्तव्यं भवति। अतः पूर्वत्र यदस्माभिः पठितं तत् किञ्चित् पुनः पुनः पठामः, अपि च बुद्धौ स्थापयामः। क्वचित् लिखित्वा नोट्स् इत्यादिकं कृत्वा संस्थापयामः चेत् पूर्वम् अवलोकयितुम् अस्माकमेव सौलभ्यं भवति। पुनः पुनः रेकार्डिङ्ग् श्रोतव्यम् इति सन्दर्भः न भवति। अतः सम्यक् अवलोक्य आगच्छामः पूर्वत्र किं जातमिति। अस्तु वा? अस्तु महोदय। अस्तु, सम्यक्। मया सर्वेभ्यः अवगतः इति भावयामः। अधुना समापयामहे। योगेन चित्तस्य पदेन वाचां मलं शरीरस्य च वैद्यकेन योपाकरोत्तं प्रवरं मुनीनां पतञ्जलिं प्राञ्जलिरानतोऽस्मि। तत्कर्म यन्न बन्धाय साविद्याय विमुक्तये आयासाय परं कर्म विद्यान्याशिल्पनैपुणम्।